हरिः ओम् नमो नमः सुप्रभातम् सप्तार्णवाः सप्तकुलाचलाश्च सप्तर्षयोद्वीपवनानि सप्त भुरादि कृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवाः सप्तकुलाः सप्तर्षयः सप्तद्वीपवनानि सप्तभुवनानि सप्तभुरादि च सर्वे मम सुप्रभातं कुर्वन्तु। तथैव सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरिपिङ्गलौ च सप्तस्वराः सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। प्रातःकाले एते मम मङ्गलं कुर्वन्तु, के सनत्कुमारः सनकः सनन्दनः सनातनः आसुरिः पिङ्गलः सप्तस्वराः सप्तरसातलानि एते मम मङ्गलं कुर्वन्तु। वयं भारतभूमौ इयं माता पृथ्वी सगन्ध सरसास्तथापः स्पर्शी च वायुर्ज्वलनः सतेजाः नभः सशब्दं महता सहैव कुर्वन्तु सर्वे मम सुप्रभातम्। इयं माता पृथ्वी गन्धयुक्तः अर्थात् सर्वत्र गन्धः प्रसरितः, तादृशी गन्धयुक्ता पृथ्वी, रसयुक्तं जलं, स्पर्शयुक्तो वायुः, तेजः प्रज्वलितम् आकाशं सशब्दम्, एते मम प्रातःकाले मङ्गलं कुर्वन्तु, एते सदा सर्वदा मङ्गलं कर्तुमर्हाः प्रकृतिस्वरूपाः, एतेषां सर्वेषां स्मरणेन मङ्गलं भवति। अस्तु, नमो नमः, सुप्रभातम्।